श्रीजातस्य शङ्करविजयेन्द्रस्थिनानदेश्च अश्रीमानस्य सत्यचन्द्रशेखरेन्द्रश्रीनामधेयस्य स्वामिनः सङ्कल्पसिद्धिद्वा सर्वाभीष्टोच्चर्थम् अश्रीमानसहर्दसगोत्रोद्भवस्य वाराणसी धर्मशूरीनामधेयस्य भगवतीनाम्न्याः काश्यपगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य सीतामहालक्ष्मीनाम्न्याः रामकुमारनामधेयस्य सवितानाम्न्याः भारद्वाजगोत्रोद्भवस्य श्रीरामनामधेयस्य श्रीरमादेवीनाम्न्याः अर्धगोत्रोद्भवस्य नागेश्वरनामधेयस्य पद्मानाम्न्याः भारद्वाजगोत्रोद्भवस्य वामराजनाम्न्याः सीतारामनामधेयस्य सुशीलानाम्न्याः राजश्रीनिवाससायरामनामधेयस्य अर्थसगोत्रोद्भवस्य शिवकुमारनामधेयस्य यजमानसमातॄणां नागलक्ष्मीनाम्न्याः कौण्डिन्यसगोत्रोद्भवस्य रावलपाडि समीर नामकुमारनामधेयस्य माधवीनाम्न्याः कार्तिकेयनामधेयस्य श्रीनित्यानाम्न्याः भारद्वाजगोत्रोद्भवस्य एडव असैमान् नीललोहितासनामधेयस्य उषा हैमवतीनाम्न्याः भारद्वाजगोत्रोद्भवस्य नागविवेकानन्दनामधेयस्य ओं दुर्गा श्रीसुधानाम्न्याः परशुरामसहस्रनामधेयस्य अनघा वैभवलक्ष्मीनाम्न्याः भारद्वाजगोत्रोद्भवस्य शिवानन्दनामधेयस्य शैलजानाम्न्याः वेङ्कट अद्वैतनामधेयस्य कौशिकगोत्रोद्भवस्य रामकृष्णनामधेयस्य श्रीलक्ष्मीनाम्न्याः पणिदत्त आदित्यनामधेयस्य सायपणि अरविन्दनामधेयस्य काश्यपगोत्रोद्भवस्य रामकृष्णनामधेयस्य अरुणानाम्न्याः कौशिकगोत्रोद्भवस्य गोत्रायाः चामुण्डेश्वरीनाम्न्याः नगेशनामधेयस्य सत्यलक्ष्मीशयनाम्न्याः षण्मुखप्रियानाम्न्याः कार्तिक श्रीरामनामधेयस्य श्रेयानाम्न्याः देवांशनामधेयस्य अर्धगोत्रोद्भवस्य ओं वेङ्कटरविकुमारनामधेयस्य लक्ष्मीपद्मानाम्न्याः वेङ्कटनागसायिगुरुसन्तोषनामधेयस्य कौशिकगोत्रोद्भवस्य श्रीमानरामकृष्णनामधेयस्य लक्ष्मीदेवीनाम्न्याः पिनाकनामधेयस्य कौण्डिन्यसगोत्रोद्भवस्य रमेशकुमारनामधेयस्य लक्ष्मीमारुतीनाम्न्याः मेघनानाम्न्याः सिद्धार्थनामधेयस्य अर्धसगोत्रोद्भवस्य शिवरामप्रसादनामधेयस्य शिवप्रियानाम्न्याः कौशिकगोत्रोद्भवस्य विजयकुमारनामधेयस्य लक्ष्मीप्रभानाम्न्याः वाधूरसगोत्रोद्भवस्य सत्यनारायणधर्मनामधेयस्य अपर्णानाम्न्याः भारद्वाजगोत्रोद्भवस्य श्रीकार्तिकशर्मनामधेयस्य माधवी कैवल्यानाम्न्याः स्प्रहीनाम्न्याः तृतीनाम्न्याः श्रीमानस्य गोपगोत्रोद्भवस्य प्रवीणकुमार यादवनामधेयस्य सिन्धुजानाम्न्याः ध्रुव आर्यनामधेयस्य काश्यपगोत्रोद्भवस्य श्रीमन्नारायणशास्त्रनामधेयस्य सौभाग्यलक्ष्मीनाम्न्याः कौण्डिन्यसगोत्रोद्भवस्य श्रीधरनामधेयस्य राजेश्वरीनाम्न्याः चिन्मयीनाम्न्याः पराधरगोत्रोद्भवस्य श्रीशीर्षनामधेयस्य पद्मानाम्न्याः सायशरत्नामधेयस्य भारद्वाजगोत्रोद्भवस्य नरेशमान्धा सायश्रुतीनामान्धानाम्न्याः द्युतीनाम्न्याः धन्वीनाम्न्याः काश्यपगोत्रोद्भवस्य पाण्डुरङ्गविठलनामधेयस्य सत्यवतीनाम्न्याः काश्यपगोत्रोद्भवस्य सागरनामधेयस्य श्रीविद्याधरीनाम्न्याः यजमानसमातॄणां पद्मानाम्न्याः अर्धगोत्रोद्भवस्य लक्ष्मीनरसिंहरावनामधेयस्य लक्ष्मीराज्यम्नाम्न्याः सायश्री हनुमप्रवीणानाम्न्याः समणबान्धवस्य क्षेमस्तैश्वर्याभिष्यर्थम् अभिमानस्य काश्यपगोत्रोद्भवस्य रामेश्वरनामधेयस्य वेङ्कटनागपद्मलतानाम्न्याः समणबान्धवस्य क्षेमस्थैरभिमानस्य वेङ्कटसुब्रह्मण्य आदित्य लक्ष्मी नरसिंह व्यासनामधेयस्य त्रिपुरेश्वरी कृष्णबाला त्रिपुरेश्वरी कृष्णबालानाम्न्याः कौण्डिन्यसगोत्रोद्भवस्य वेङ्कटरमण शर्मनामधेयस्य लक्ष्मीराज्यन्नाम्न्याः वेङ्कटसुब्रह्मण्य साई श्रीकृष्णनामधेयस्य कौण्डिन्यसगोत्रोद्भवस्य रमेशनामधेयस्य सावित्रीनाम्न्याः नरजनकार्तिकनामधेयस्य सीतारामाञ्जनेयशास्त्रीनामधेयस्य सूर्यनारायणशास्त्रनामधेयस्य समबान्धवस्य
क्षेमस्थैर्यधैर्यशायरारोग्य शकलेश्वर्याभुश्चर्धम् अस्मिन् आलयपालकसङ्घसभ्यानां सर्वेषां कार्यकर्तॄणां भर्तॄणां सर्वेषां द्रव्यदातॄणां च क्षेमस्थैर्यधैर्यशायरारोग्य सकलेश्वर्याभुश्चर्धम् अस्य देवदेवस्य भगवतः श्रीमन्नारायणस्य अगणितानेकदिव्यावतारस्य आदिमज्जां त्रैदस्य परव्यूहैभवां दर्यामच्च स्वरूपधारिणः स्वामिनः श्रीभूनीलालक्ष्मीनारायणस्वां कृपया परिपूर्णां साचर्दं सुदर्शनकृपया परिपूर्णां सा सिद्धिद्वारा सनातन धर्माचरणयोग्यता सिद्धिद्वारा सर्वाभिश्वचर्धं सर्वधर्मरक्षणाश्चर्धं सर्व उपद्रवशान्तिद्वारा सर्वाभिश्वचर्धं सर्वेषां प्राणिनां सद्भावना सिद्धिद्वारा सर्वाभिश्वचर्धं विशेषण सुदर्शनलक्ष्मीनारायणज्ञसहित महासुदर्शयज्ञाक्षे कर्मणि अस्मिन् दिवसे विशेष ओं स्नपनाक्षं कर्म करिष्यमाणः सुदर्शनमहामन्त्रानुष्ठानाक्षं कर्म करिष्ये ओं भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुज्झातो भगवन् ध्यात्वा भगवत्कर्म भगवान् मन्यताम् अस्य श्री महर्षि